महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं। श्री ह्रीं क्लीं
महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवनमहालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं
महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं
ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ह्रीं ह्रीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं
महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं लक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं
महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं श्री ह्रीं ह्रीं त्रिभुवन महालक्ष्म्ये अस्माकं